यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवताः यत्रैतास्तु न पूज्यन्ते सर्वास्तत्र फलाः क्रियाः। इदमस्तु नारीणां नमः। नारीभ्यः नरेभ्योऽपि। सर्वदा सफलताम् अभिलषमाणाः अयि प्रियाः प्रेक्षकाः, नारीणां पूजनीयतायाः महनीयतायाश्च गुणगानं कुर्वत् नारीद्वयं समुपस्थितमस्ति भवतां स्वागतार्थम्। इयमहं दीप्तिः। अहं च वर्ते सत्यप्रिया। दीप्ते सदैव सहर्षं सविनोदं च कार्याणि सम्पादयन्ती नारी सर्वेष्वपि रूपेषु सिद्ध्यति सुखवर्षिणी। सर्वप्रकारकं दुःखं स्वयं सोढ्वा अपाकरोति असौ अस्मदीयं किल्बिषं कठोरमपि अनुभवम्। आम्, मातृरूपेण बाल्यकालादेव अस्माकं दुःखहारिणी सुखसंसारिणी च सा नारी। अतः कथं न भवेत् सर्वेभ्यः साक्षात् आदर स्नेहे प्रतिमूर्ति रूपिणी सा। किमधिकं वक्तुं शक्नुमो वयं मातृप्रशंसायां। तावत् मातृस्वभावः तद्रूपप्रभावश्च विस्तीर्णं मातृस्वरूपं पुनरवगम्य अनेन सुभाषितेन स्वयं निभालनीयः। माता धरित्री जननी दयार्द्र हृदया शिवा देवी त्रिभुवन श्रेष्ठा निर्दोषा सर्वदुःखहा। माता धरित्री जननी दयार्द्र हृदया शिवा देवी त्रिभुवन श्रेष्ठा और निर्दोषा, इन सभी स्त्रियों के स्वरूपों को दुखों का नाश करने वाला कहा गया है। Mother, brimming with compassion and love, thinking good for all, best of all creations and free of evil. These are the qualities that make women dispeller of all griefs. साधु सुभाषितं सत्यप्रिये निरंतर प्रवाहशीले जगत्यस्मिन् मन्ये नदी इव न कोऽपि, यतः सा तु निरन्तरं स्वमार्गं स्वयमेव सृजति। जीवन प्रवाहं संयुज्य सा जीवनस्य एकैकामपि गतिं सानन्दं यापयति। नाम तद् बाल्यात् प्रेरितं चाञ्चल्यं भवेत् उत पश्चात् आगतं परं गाम्भीर्यमेव वा? अथ मातृसमं तदीयं जीवनदातृरूपं भवेत् आहोस्विद योद्धृरूपेण स्वमार्ग निर्माणमेव वा? समग्रतः सर्वस्यां स्थित्यां सा सर्वदा संसारं प्रवाहशीलत्वमेव ननु संशिक्षयति। आम्, एतदेव प्रवाहशीलत्वं ख्यापयति अस्मदीयः प्रवाहि वार्ता रूप प्रक्रमोऽयम्। प्रधानमंत्री नरेंद्र मोदी ऐषमः मैरीटाइम इंडिया इत्याख्य शिखर सम्मेलनस्य विहितवान् शुभारम्भम् अवसरेऽस्मिन् सकलोऽपि संसारस्तेन भारतीय विकास यात्रायां भागं ग्रहीतुं समामन्त्रितः। प्रधानमन्त्रिणा उक्तं यत् प्रशासनं जलमार्गे एवं विधं निवेशं करोति यथा पूर्वं कदापि न अभूत्। विदेशमन्त्रिणा एस जयशंकरेण ढाकायां विदेशमन्त्रिणा AK अब्दुल मोमिन इत्यनेन साकं विहितं द्विपक्षीयोपवेशनम्। उपवेशनेऽस्मिन् पारस्परिक सम्बन्धान् समेत्य अस्मिन्नेव मासे समायोज्यमानायाः प्रधानमन्त्रिणः ढाका यात्रायाः सज्जाम् आधृत्य अपि चर्चा विहिता। उपराष्ट्रपतिः एम वेंकैया नायडुः भारतीय प्रौद्योगिकी संस्थान तिरुपतेः षष्ठ संस्थान दिवस समारोहं सम्बोधितवान्। इतः प्राक् उपराष्ट्रपतिना अत्रत्ये परिसरे समायोजितायाः एकस्याः प्रदर्शन्याः अपि विहितम् अवलोकनम्। प्रशासनेन ईज ऑफ लिविंग इंडेक्स इति नगरेषु जीवनगुणवत्ता सूचकाङ्कः, म्युनिसिपल परफॉर्मेंस इंडेक्स इति ऐषमः नगर निगम प्रदर्शन सूचकाङ्कः इत्यनयोर्विहितं सर्वसमक्ष समुपस्थापनम्। 10 लक्षाधिक जनसंख्या सूचौ बेंगलुरु नगरं, 10 लक्षतोल्प जनसंख्या सूचौ च शिमला नगरं वर्तते प्रथमे स्थाने। राजधानी दिल्ली च 13 स्थाने अस्ति। देशे कोरोना प्रतिरोधी सूच्यौषध निर्मातृ समवायेन भारत बायोटेक इत्यनेन कोरोना सूच्यौषधस्य
तृतीयचरणस्य परीक्षणे इदं सबलं प्रतिपादितं यत् स्वदेशनिर्मितं कोवैक्सीन् इत्याख्यं सूच्यौषधं प्रतिशतमेकाशीतिमितं प्रभावी वर्तते। विपक्षेण तावत् सूच्यौषधस्य निर्माणं तदीयापत्कालिकप्रयोगानुमतिं चाधिकृत्य बहुविधः आसीत् संसृष्टः विवादः। राष्ट्रपति रामनाथ कोविंदेन दिल्ल्यां भारतीयसेनायाः प्रथिते RR इत्याख्ये चिकित्सालये कोवैक्सीन् नामधेयं कोरोनारोधी सूच्यौषधं स्वीकृतम्। राज्यस्तरे राज्यपालान् मुख्यमन्त्रिणश्च समेत्य क्रीडाजगतः चलच्चित्रजगतोऽपि तावत् प्रख्यातजनैः सूच्यौषध प्रयोगाभियाने गृह्यते सविश्वासं भागः। म्यांमारे सैन्यद्वारा बलात् शासन परिवर्तनं विरुध्य प्रवर्तमाने प्रदर्शने 38 जनाः मृत्युम् उपगताः। नैके जनाश्च भूताः व्रणिताः। इंडोनेशिया, मलेशिया, फिलीपीन्स, सिंगापुर देशैः आंग सांग सूची इत्येनां समेत्य अन्य राजनेत्रीन् विमुक्तुं विहितम् आह्वानम्। दर्शकाः, जगति यत् किञ्चिदपि दृश्यते तस्य परिकल्पना विना नार्या न संभवति सम्पूर्णा। यथा पृथ्वी सर्वेषामपि भारं संवहति प्रेम्णा सहनशीलतया च सर्वान् सम्पोषयति गरिम्णा, स्वास्तित्वमपि संवर्धयति सधैर्यम् असौ महिम्ना, तथैव अद्यतनी नारी अपि सर्वक्षेत्रेषु अस्ति कार्यकुशला सफला च। सत्यम्, यथा विषमपरिस्थितिषु अपि एषा धरित्री सम्पोषण स्वभावं न परित्यज्यति, तथैव संस्कृतसेवायां संलीनाः नार्योऽपि दृश्यन्ते। आम्, अत एव संस्कृतसेवायां संलीलानां भाषाप्रवीणानां तिसॄणां नारीणां साफल्यगाथां निरूपयामः वयम् एतस्मिन् प्रतिवेदनविशेषे। प्रोच्यते यत् कस्मै अपि मानवाय ज्ञानार्जनस्य अवस्था निर्धारिता न भवति, परं यदि नैक संघर्षेभ्यः पश्चात् काचन महिला ज्ञानार्जने साफल्यम् अधिगच्छति तर्हि सा कस्यापि देशस्य भाग्यं परिवर्तितुं शक्नोति। अद्य अस्माकं समक्षं तिस्रः तेजस्विन्यः सन्ति, याभिः असंख्य काठिन्यानन्तरमपि केवलं निज दृढेच्छाशक्त्या संस्कृत ज्ञानस्योच्चतम सोपानानि प्राप्य समग्रः समाजः सम्प्रेरितः। प्रथमा तेजस्विनी वर्तते उज्जैनस्य डॉक्टर शशिकला रावलवर्या, या हि अधुना वयसा 80 वर्षीया विद्यते। अनयास्मिन् वयसि विक्रमो विश्वविद्यालयात् संस्कृत भाषायां विद्यावारिधेः उपाधिः गृहीतः। वयसः 16 वर्षे एव पितुः देहावसानानन्तरं परिवारस्योत्तरदायित्वं तया निर्व्यूढम्। तत्पश्चात् वृत्तिः प्रारब्धा। सा प्राशासनिके विद्यालये आङ्ग्ल प्रवक्तिपदं प्राप्य 2002 वर्षे सेवानिवृत्ता अभवत्। 11 वर्षे तया ज्योतिषविषये आचार्योपाधिं समर्ज्य प्रथमस्थानं प्राप्तम्। अत्रावधौ तया कष्टप्रदः स्तनकर्करोगोऽपि पराजितः। निश्चप्रचंसा वयसः 80 वर्षे संस्कृते विद्यावारिधिम् अधिगत्य समाजाय सञ्जाता प्रेरणा मूर्तिः। संस्कृत भाषाया अध्ययनं मे जीवनस्य विशेषा उपलब्धिः अस्ति। अद्य संस्कृत भाषायाः विश्वस्तरे समुन्नयस्य अत्यन्त आवश्यकता अस्ति। यो भी ज्योतिषशास्त्रम् अधिकृत्य अनुसन्धानम् अवश्यं कर्तव्यम्। ज्योतिषशास्त्रं खगोलीय रहस्यानाम् एका अनुपमा विद्या अस्ति। सम्प्रति उत्तरप्रदेशस्य एकस्मात् लघुग्रामात् मौतः वर्तते द्वितीया तेजस्विनी डॉक्टर जहां आरा। तया पितृभ्यां गृहे एव संस्कृतस्य प्रथमसंस्कारः प्राप्तः। सामाजिकौ सौहार्दाय तया प्राचीन भारतीय धर्मग्रन्थेषु मानवीयमूल्याधृतम् अनुसन्धानं प्रारब्धम्। अलीगढ़ मुस्लिम विश्वविद्यालयात् संस्कृतरूपकेषु इंगितसमस्याः आधृत्य विद्यावारिधीत्युपाधिः प्राप्तः।
ततः परं डॉक्टर जहां आरा महाभारते प्रतिबिम्बिताधुनातनौ सामाजिकसमस्यानां निदानम् इति विषये PDF इति शोधकार्यं कृतवती। सा अधुना अन्तर्जालमाध्यमेन जनान् नित्यं पाठयति संस्कृतं निःशुल्कम्। मम प्रियपुत्रा गुफ्रानुल है महोदय तथा च मदीयमात्रा अफ्रोज रबी महोदया सर्वदा आत्मविश्वासस्य रक्षायै समुपदिष्टा। संस्कृतभाषाद्वारेण च मदीय भारतगौरवरक्षा समुपदिष्टा। संस्कृतं प्रति मम आकर्षणम् अस्याः भाषायाः जीवातुभूतं विद्यते। इयं भाषा मानवस्य सर्वोच्च बौद्धिकचेतनायाः प्रकाशोत्सवो वर्तते। सम्प्रति भारत भारती उपासना परा तेजस्विनी तृतीया। असौ वर्तते मेक्सिको नगरे लब्धजन्मा स्पेन देश वास्तव्या मारिया रुइसः। मारियायाः प्रारम्भिकं जीवनम् अत्यन्तं संघर्षमयम् अवर्तत। समाजशास्त्रस्य अध्ययनानन्तरं तया स्पेन देशे एयर होस्टेस अर्थात् विमानोपरिचारिका रूपेण कार्यम् अपि कृतम्। परं भारते समागत्य संस्कृतभाषायाः महत्त्वम् अवगम्य तया संस्कृतसेवायाः सङ्कल्पः स्वीकृतः। गुरुचरणेषु उपविश्य अधीत्य च मारिया सम्पूर्णानन्द संस्कृत विश्वविद्यालये सुवर्णमयम् ऐटियं रचितवती। तया पूर्वमीमांसा दर्शने शास्त्री इत्ययम् उपाधिरपि अधिगतः। तदनु आचार्यकक्षायां स्वर्णपदकम् अपि प्राप्तम्। भारतं सनातनविद्यायाः राष्ट्रमस्ति। पूर्वमीमांसायाम् अनुसन्धानं कृत्वा मया भारतीयदर्शनस्य विषये विशिष्टज्ञानं प्राप्तम्। अतः अहं संस्कृतभाषायाः प्रचारं प्रतिगृहं गत्वा कर्तुम् इच्छामि। आसां तिसृणां महिलानाम् अदृश्य जीवन संघर्षस्य कथा किञ्च संस्कृतभाषायाः समुन्नतिं प्रति तासां विशेषोपलब्धयः अन्ताराष्ट्रीय महिला दिवसम् इतोपि विशिष्टम् उपपादयन्ति। वार्तावल्यै सुनीलः जोशी। शोभनम्। महिलाः न केवलं संस्कृतं पारम्परिकमेव क्षेत्रं वर्तन्ते सुशोभयन्त्यः, अपि तु नवीनानि क्षेत्राण्यपि संसेवन्ते इमाः। पारम्परिकम् आधुनिकमपि क्षेत्रं याः सहैव विद्यन्ते सम्पोषयन्त्यः तासु एकतमा विद्यते बेङ्गलूरु वास्तव्या डॉक्टर SR लीला। सैव समुपस्थितास्ति अध्यन्तर्जालम् अद्यतन त्रिज्या प्रभागे अस्माकं। निभालयामः तदीय व्यक्तित्व विशदकं संवाद विशेषमिमम्। अभूतपूर्व प्रतिभा संपन्ना नारी शक्ति स्वरूपिणी महिला या न केवलं संस्कृत शिक्षा क्षेत्रे अपितु संस्कृत चलचित्र जगति अपि स्वीयं कीर्तिमानं स्थापितवती। नैकेषां संस्कृत चलचित्राणां वृत्तचित्राणां लेखिका, निर्मात्री, निर्देशिका, अभिनेत्री, नैकेषां पुस्तकानां प्रणयिनी, बेङ्गलूरुस्थस्य विश्वविद्यालयस्य पूर्वविभागाध्यक्षा, वर्तमानसमये कर्नाटक विधान परिषदः सदस्या, नैकेषां समाजसेवी संघटनानां सदस्या सैषा अस्ति डॉक्टर SR लीला महाभागा। प्रियदर्शकाः, अद्य अस्माकं पुरतः विद्यते संस्कृत शिक्षा जगतः मूर्धन्य विदुषी डॉक्टर SR लीला महाभागा, यया न केवलं संस्कृत शिक्षा क्षेत्रे अपि तु चलचित्र विनिर्माणेऽपि कीर्तिमानं स्थापितं। वार्तावली कार्यक्रमे भवत्याः हार्दं स्वागतं व्याहरामि। नमांसि भूयांसि, अहमपि अतीव सन्तुष्टा अत्र आगन्तुम्। महोदया, सुदूर ग्रामवर्ती प्रदेशात् आगत्य भवत्या कला, संस्कृत, संस्कृति, राजनीति क्षेत्रेषु विशिष्टं पदम् अवाप्तं। मन्ये नास्ति सर्वं सरलमिदं। कियती संघर्षपूर्णा आसीत् भवत्याः यात्रेयम्? अस्माकं समुदायः हिन्दू समाजः यः अस्ति, अत्र स्त्रीणां शिक्षणस्य कृते अवकाशः
विद्यते। तदर्थमेव वयं स्त्रियः अपि एतावत्पर्यन्तम् आगन्तुं तत्र तत्र अस्माकं कार्यदक्षतां प्रदर्शयितुम् अवकाशः समुपलब्धः। महोदय, विशेषतः पुरुषप्रधानसमाजेऽस्मिन् काठिन्यम् अनुभवन्ती भवती कथं स्वीयं लक्ष्यम् अधिगतवती? पुरुषप्रधानमिति अहं सम्पूर्णतया न वक्तुमिच्छामि, यतः पुरुषाणाम् अस्माकं कृते, स्त्रीणां कृते बहु उत्साहः प्रोत्साहः दीयते तत्र तत्र। अतः पुरुषप्रधानसमाजः इत्युक्तेपि स्त्रीणाम् अवकाशः नास्ति इति न। सामान्यतः यदा उद्धरेद आत्मनात्मानम् इति प्रवर्तन्ते जनाः, तत्र अवकाशः लभ्यते एव। ममापि तथैव अभवत्। महोदय, भवत्या स्नातकशिक्षा विज्ञानविषयम् अधिकृत्य कृतं, तावत् कथं संस्कृतभाषां प्रति रुचिरुत्पन्ना इति मे जिज्ञासा। संस्कृतं तु मम बहिश्चराः प्राणाः। आदिकालात् बाल्यादारभ्य संस्कृतविषये विशेष रुचिः समुत्पन्ना। इदानीमपि जनाः वदन्ति खलु दि संस्कृत एफेक्ट् इति। तत्र श्रवणमात्रेणैव तत् मनोहारी भवति। तादृश संस्कारः गृहे आसीत्। भाषां न वदन्ति जनाः, परन्तु संस्कृतश्लोकानां, संस्कृतपरिसरस्य तत्र अवकाशः आसीत्। तत् श्रुत्वा संस्कृतविषये अस्माकं तु अतीव रुचिरुत्पन्ना। यदा अहं विज्ञानपदवीं प्राप्तवती, तत्सन्दर्भेपि संस्कृतकाव्यानां, कालिदासभासादि काव्यानां, नाटकानां क्वचित् अध्ययनमासीत्। तदनन्तरं मया तु चिन्तितं प्रायः संस्कृतमेव मम जीवनं, तदर्थमेव इतः परं मया कार्यं करणीयं, तद्विना मम जीवनम् अधन्यं भवति इति चिन्तयित्वा संस्कृतक्षेत्रम् अधिगतवती। संस्कृतशिक्षिका रूपेण संस्कृतपठनपाठनाय, संस्कृतप्रचारप्रसाराय च कथं भवत्या साफल्यम् अधिगतम्? यतः अस्माकं महाविद्यालये संस्कृतस्य विशेष अवकाशः आसीत्। तदर्थम् अस्माकं महाविद्यालये कश्चन विशेषप्रयत्नः विहितः, विशेषकार्यक्रमः अपि निरूपितः। कः इत्युक्ते वार्षिकसंस्कृतरूपकस्पर्धा इति। अस्माकं महाविद्यालये, NMKRV महाविद्यालये 30 वर्षाणि यावत् संस्कृतरूपकस्पर्धा आसीत्, प्रचालिता मया। तत् सन्दर्भे छात्राणाम् अत्र अभ्यासः, नाटकाभ्यासः, रङ्गमञ्चाधिगमनम् इत्यादि विषयेषु मम रुचिः उत्पन्ना। भवती तु संस्कृतनाटकानां, संस्कृतचलच्चित्राणां निर्देशिका, अभिनेत्री, लेखिका, कथासंयोजिका च आसीत्। एतत् सर्वं भवत्याः कलाप्रवीणतां द्योतयति। कथं बौद्धिकपठनपाठनयुता महिला भावप्रधानं कलादिविषयं प्रति समाकृष्टा, साफल्यं चापि अधिगतम्? मया 4 चित्राणि निर्मितानि। अत्यन्तं नूतनम् इत्युक्ते शिवसूत्रजालः इति। पाणिनिमहर्षिणा यद् भारतीय वर्णमाला मूलं माहेश्वरसूत्राणि दत्तानि, तद् अधिकृत्य मया चित्रं निर्मितं। किमर्थं निर्मितम् इत्युक्ते, तद् सर्वे जानन्ति, भाषाभिज्ञः पाणिनिमहर्षिः। पश्यन्तु, अस्माकं ज्ञानपरम्परायां 5 महर्षयः, 5 मनीषिणः अतीव प्रसिद्धाः, भारतीयानां सर्वेषां कार्तज्ञमर्हन्ति। इदानीं पश्यन्तु, अस्माकं लोकव्यवहारे सामान्यतः सर्वेषां स्मरणं भवति। कौटिल्यस्य, तथा पतञ्जलिमहर्षेः, भरतमुनेः, एवञ्च वैद्यशास्त्रप्रणेतॄणां।
परन्तु पाणिनिमहर्षेः कुत्रापि सामान्यतः स्मरणं न भवति। अन्यच्च पश्यन्तु, अत्र वाङ्मे मनसि प्रतिष्ठिता मनो मे वाचि प्रतिष्ठितमिति वेदमन्त्रः। तत्र अस्माकं चिन्तनमूलं भाषा। भाषायाः परिष्कारः, शब्दशुद्धिः, भाषा क्रमसम्पन्नता इत्यादि सम्पादितवान् महर्षिः भगवान् पाणिनिः। तथापि पाणिनिमहर्षिं वयं न स्मरामः सामान्यतः लोकव्यवहारे। एतद् विज्ञाय पाणिनिमहर्षिः अपि अस्माकं कार्तज्ञम् अर्हति, नमस्करणीयः सर्वथा इति कृत्वा माहेश्वरसूत्राणि अधिकृत्य तस्य परिचयार्थं 54 निमेषपर्यन्तम् एकं चलच्चित्रं निर्मापितम्। महोदय, भाषानुवाद क्षेत्रे भवत्या विशिष्ट योगदानं वर्तते। संस्कृत, आङ्ग्ल, कन्नड भाषासु भवत्याः सर्वाधिकं प्रियं पुस्तकं ज्ञातुमिच्छामि। संस्कृतं तु प्रियतमम् इति उक्तं। सर्वभाषाः अपि, सर्वभाषामयी सरस्वती इति अस्माकं लोकोक्तिः, अनन्तरं निष्ठा वर्तते। अतः सर्वाः भाषाः मया इष्टाः एव। परन्तु कन्नड परिसरे कर्नाटके अहं वसामि, तन्निमित्तं कर्नाटकभाषायाः अभिवृद्धिः मत्कृते सम्यक् जाता। अतः आङ्ग्लभाषातः, संस्कृतभाषातः कन्नडभाषां प्रति अनुवादः मया कृतः। उदाहरणार्थं कथासरित्सागरस्य प्रतिश्लोक अनुवादः कन्नडभाषायाम् अभवत्। तत्र एकं लम्बकं मयापि कृतमस्ति। एवमेव काव्यकण्ठ गणपति महोदयः, रमणशिष्याः एते महोदयाः, एते महायोगिनः, एतेषां जीवनम् अधिकृत्य तच्छिष्याः कपालीशास्त्री महोदयः वासिष्ठवैभवम् इति पुस्तकं रचितवान्। तत् आङ्ग्लभाषायां मया कृतं, केनचित् मत्कृते उक्तम्। एवं बहु रुचिराः विषयाः सन्ति, प्रबोधात्मकाः। भवत्यः आङ्ग्लभाषायां न कुर्वन्ति चेत् कथं लोकः जानीयात् एतत् सर्वम् इति उक्तम्। अतः तत् ग्लोरी आफ् वासिष्ठगणपति इति कृत्वा वासिष्ठवैभवस्य आङ्ग्लभाषायाम् अनुवादः समुत्पन्नः तत् सन्दर्भे। महोदय, महिला दिवसमुपलक्ष्य महिलानां कृते भवत्याः महत्वपूर्णः सन्देशः। एतद् मम अनुभवगम्या वर्तते। अनुभवात् मया ज्ञातं किमित्युक्ते, उद्धरेद् आत्मनात्मानं, यथा गीताचार्यः वदति तथा सर्वेषामपि मार्गदर्शकं वाक्यमिदम्, उद्धरेद् आत्मनात्मानं। ये अन्ये भवन्ति अस्माकं साहाय्यं कर्तुं जनाः, तथापि यदि अस्मासु सः उत्साहः नास्ति चेत्, अग्रे गन्तुम् इच्छा नास्ति चेत् प्रायः अधिकं कर्तुं न शक्यते। अन्यच्च अस्माकं संस्कृतसाहित्ये, भारतीयसाहित्ये विशिष्य स्त्रीणां कृते बहु आदरः अपि दर्शितः। अनादरः अपि वर्तते, यथा मया पूर्वमेव उक्तं, पुरस्कारः तिरस्कारः अपि। परन्तु अत्र वराहमिहिरस्य महोदयस्य वाक्यमेकं स्मरामि। तत्र स्त्रीप्रशंसाध्याये सः स्त्रीविचारे एवं प्रशंसते। किमित्युक्ते, सोमस्तासाम् अदात् शौचं गन्धर्वः शिक्षिताङ्गिरम् अग्निश्च सर्वभक्षित्वं तस्मान् निष्कसमा स्त्रियः इति स्त्रीणां विचारे अतीव प्रशंसावाक्यानि उक्तानि। अतः अस्माकं परम्परायां स्त्रीविचारे गौरवम् आदरः दर्शितः अस्ति। तेन अहं तु अतीव तृप्ता। अस्माभिः सह संवादार्थं बहुशो धन्यवादः महोदय। बहु बहु धन्यवादाः। शोभनम्। संस्कृत विदुषी, राजनीति विदग्धा, अभिनय प्रिया च संस्कृता नारी कस्मै न स्यात् प्रशंसार्हा। अभिनयेन सहैव गीतं संगीतं च विस्मारयितुं क्षमेत कः? गीतं
उचितं स्मारयति भवति। प्रियदर्शकाः, अस्मदीय गीतानुवाद स्पर्धागतं गीतमिदं स्मरन्ति वा? खोया खोया चाँद, खुला आसमान, आँखों में सारी रात जाएगी, तुमको भी कैसे नींद आएगी, ओ खोया खोया चाँद। दर्शकाः, विना गीतानुवाद प्राप्तिं तु कथमिव जानीमो वयं निर्णायकमण्डलसदस्याश्च यत् स्निह्यन्ति समेऽपि संस्कृते पूर्ववद् एव इति। आम् दर्शकाः, अतः संस्कृतस्नेहेन समं सप्रयत्नं खोया खोया चाँद खुला आसमा एतस्य गीतस्य समुचितं विधाय अनुवादं सत्वरं प्रेषयन्तु सर्वे। ततश्च अग्रिमे अंके स्पर्धा विजेतॄणामोद्घोषणं विधास्यते अस्माभिः। प्रियाः प्रेक्षकाः, अधुना तु आगतास्ति कार्यक्रमसमापनवेला। अतः अनुज्ञापयन्तु अस्मान् पुनर्नवमङ्कं समुपस्थापयितुम्। तावत् नारी महात्म्यं हृदि धारयन्तः, नारायणीं च संस्मरन्तः, तदनुगुणं च समाचरन्तः समेऽपि संवर्धयन्तु स्वस्मिन् नारायण स्वरूपम् इति शुभं समभिलष्य पुनः कुर्मः। नमो नमः।